ओम श्री गणेशाय नमः। श्री उच्चष्टगणेशस्तवराजः नमामि देवं सकलार्थदन्तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च केयूरिणं हारकिरीटदुष्टं चतुर्भुजं पाशवराभयानि श्रीणिं वहन्तं गणपं त्रिनेत्रं सचामरस्त्रीयुगलेन युक्तं षडक्षरात्मानमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनुज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवन्द्यं सुकृतैकगम्यं इष्टं वीरमस्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये भवाख्यदावानलदैहमानं भक्तं स्वकीयं परिसिञ्चते यः गण्डश्रुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमूरिनेत्रं शिवस्य मौलाभवलोक्य चन्द्रं सुषुण्डया मुग्धतया स्वकीयं भग्नं विषाणं परिभाव्य चित्ते आकेष्टचन्द्रो गणपोऽवतान्नः पितुर्जटाजूटतटे विलोक्य भागीरथीं तत्र कुतूहलेन विहर्तु कामः समहीर्षपुत्र्या निवारितः पातु सदा गजास्यः लम्बोदरो देवकुमारसङ्घैः क्रीडन् कुमारं जितवान् निजेन करेण चोत्तोल्यननर्तरम्यं दन्ताबलास्यो भयतः सपायात् आगत्य योचैर्हरिणा विपद्मं ददर्श तत्राशु करेण तच्च उद्धर्तुमिच्छन् विधिचाटुवाक्यं श्रुत्वा मुमूचा वदनो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नं तु गुञ्जद्भ्रमरावलिम्बै तां श्रोत्रतालैरपसारयन्तं स्मरेद्गजास्यं निजहत्सरोजे विश्वेशमौले स्थितिजन्मुकन्या जलं विहित्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हस्तिमुखः सपायात् इष्टं वीरमस्यं कृषिणाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लेष्ठकरं गणेशं ध्यायेत् स्वचित्ते सकलेष्टदन्तं सभीष्ममातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास षडाश्यपीतौ स्वार्धं मुदेशौ कलभाननुस्तु तं वामनाङ्गं शिशुभावमाप्तं केनापि सत्कारणतो धरित्र्यां वक्तारमाद्यं निगमालिकानां लोकैकवन्द्या प्रणमामि विघ्नम् आलिङ्गितं चारुरुचा मृगाख्य सम्भोगलोलं मदविह्वलाङ्गं विघ्नौघविध्वंसनसक्तमेकं नमामि कान्तं दुरदाननन्तं हिरण्य उद्यद्रविकोटिकान्तः पञ्चाननेनापि विचुम्बितास्यः मुनीं सुरान् भक्तजनांश्च सर्वान् सपातुरत्यासु सदा गजास्यः द्वैपायनोक्तं सुविचार्येण स्वदन्तकोट्या निखिलं लिखित्वा दत्तं पुराणं सुतमिन्दुमौले समग्ररूपं मनसा स्मरामि क्रीडाप्रवृत्ते जलधाधिवास्ये लीलाजलेधानुपतिः प्रभीतः विचिन्तकश्चेति सुरास्तदातं विश्वेश्वरं वाग्भिरभिष्टुवन्ति वाचां निमित्तं हनिमित्तमाद्यं पदं विलोक्य निखिलस्तुतीनां सर्वैश्च वन्द्यो न च तस्य वन्द्यः स्थाणुः परं रूपमसौ सपायात् इमां स्तुतिं यः पठति भक्त्या समाहितप्रीतिरतीव शुद्धः संसेव्यते चेन्दिरया नितान्तं दारिद्र्यसङ्घं सविदार्ययेन्नः